श्री गुरुभ्यो नमः। ओम नमः पतंजलि शब्द विद्या संप्रदाय कर्तृभ्यो नमः। हरिभ्यो गुरुभ्यो वंशर्षिभ्यो नमो नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभावि च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। तत्र अस्माभिः यः दृष्टं आद्गुणः इति सूत्रम् आरब्धमासीत्। एकः पूर्वपरयोः इत्यधिकारः वर्तते तत्र। ततः प्राग् इक्सन्धिः एत्सन्धिः च यः विवृतः तत् किम् आसीत् इत्युक्ते तयोः विषये एकस्य वर्णस्य स्थाने वर्णान्तरं निमित्तीकृत्य तत्र परिवर्तनं जायमानम् आसीत्। इदानीम् एकः पूर्वपरयोः इत्यधिकारे तु वर्णान्तरं निमित्तीकृत्य यदा परिवर्तनं भवति पूर्वस्य परस्य उभयोः स्थाने एकः कश्चन आदेशः कश्चन विकारः अथवा एवं तत्र परिवर्तनं यत्किञ्चित् जायते तत्र उभयोरपि स्थाने भवति इति सूचयितुम् एकः पूर्वपरयोः इत्यधिकारः आरब्धः। तस्मिन् अधिकारे प्रथमं सूत्रं तत्र विवृतमासीत् आद्गुणः इति। तत्र अचि इति अनुवर्तते। आदिति पंचमी किमपि न श्रूयते इति वा कुतः न श्रूयते भोः? आदिति पंचमी अतः अवर्णादित्यर्थः तत्र दीयते न तु तत्र तपरकरणमिति भ्रमः मास्तु। एवञ्च अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुणः इति अत्रैव सूत्रे वर्तते इति एकः गुणः इत्यादेशः भवति। उदाहरणानि अपि अस्माभिः क्रमेण दृष्टानि आसन्। सुरेश घोष जी कृपया तत्र वीडियो म्यूट् कुर्वन्तु। ओडियो पुनः पुनः वक्तव्यस्य अपेक्षा न भवेत्, मध्ये अन्येषां क्लेशः भवति। एवञ्च इकोयणजि इत्यतः अचि इति अनुवृत्तं किल, अतः तत्र अवर्णादचि परे पूर्वपरयोः एकः गुणः आदेशः भवति। तत्र उदाहरणमासीत् उपेन्द्रः रमेशः गङ्गोदकम्। एतत्त्रयमपि अस्माभिः दृष्टम्। उपेन्द्रः इत्यत्र उप इत्यत्र यः अन्तिमः अकारः परत्वेन अज्वर्णः इकारः तयोः द्वयोः अकार इकारयोः स्थाने स्थानसाम्यात् कण्ठतालुस्थानिकः एकारः गुणत्वेन भवति। अदेङ्गुणः इत्यत्र एकारः गुणत्वेन उपात्तः। एवमेव रमेशः इत्यत्रापि रमा ईशः इति वर्तते। उभयत्रापि दीर्घवर्णो वर्तते आकारः ईकारश्च। तत्र प्रत्याहारेषु तद्वाच्यवाच्ये निरूढालक्षणा यदि स्वीकारात् दीर्घादीनामपि ग्रहणं तत्रैव भवति। जातिपक्षः स्वीक्रियते चेदपि तथैव अष्टादशानाम् उपस्थितिः यथा भवति तत्तद्भेदानां। तर्हि रमा ईशः इत्यत्रापि आकार ईकारयोः स्थाने जायमानः गुणः एकारः न तु तत्र चतुर्मात्रिकः इति प्रसङ्गात् यदा अदेङ्गुणः इति सूत्रम् अस्माभिः प्रतिपादितं तत्र अदेङ् इत्यत्र अत् एङ् इति वर्तते अच्च एञ्च। तत्र तपरकरणस्य फलं तपरस्तत्कालस्य तः परः यस्मात् तात्परश्च यः उच्चार्यमाणः समकालस्यैव संज्ञा स्यादित्युक्ते अदेङ्गुणः इत्यत्र यादृशः एकारः ओकार गुणत्वेन उपात्तः नाम यस्य एकारस्य ओकारस्य च गुणसंज्ञा विहिता तादृश एव एकारः ओकारः अत्र गुणत्वेन भवति तपरकरणात् इति तत्र निरूपितमासीत्। तत्र फलमत्र इदानीं द्रष्टुं शक्यते। इदमेव उदाहरणं तत्रापि प्रदर्शितमासीत् रमेशः गङ्गोदकम् इत्यादि। गङ्गोदकम् इत्यत्रापि गङ्गा उदकं तत्र आकारः वर्तते परत्वेन उकारः वर्तते। तर्हि आकारः अवर्णः परत्वेन उकारः अज्वर्णः। तर्हि अजिपरे पूर्वपरयोः आकार उकारयोः स्थाने जायमानः एकः गुणः स्थानसाम्यात् ओकारः भवति इति एतावत्पर्यन्तम् अस्माभिः आगतम्। ततः इदानीं
कृष्णरिद्धिः इति वर्तते। कृष्णस्य रिद्धिः कृष्णरिद्धिः इति कृष्णरिद्धिः इति तत्र समस्तं रूपं भवति। तत्र कृष्णरिद्धिः इति यद्वर्तते तत्र तावत् कृष्ण इत्यत्र अकारः वर्तते नकारात् परत्वे सः अवर्ण अवर्णाद् अचिपरे अजित्युक्ते ऋकारः तर्हि ऋवर्णः यः वर्तते परत्वेन तर्हि पूर्वपरयोः उभयोरपि स्थाने एकः गुणः भवेत् इत्युक्ते स्थानसाम्यादिदानीं द्रष्टव्यं चेत् किं कर्तव्यम् तत्र अदेङ्गुण इति सूत्रे गुणसंज्ञा केवलम् अकार एकार ओकार इति त्रयाणां प्रकृते यदा तावदस्माभिः आदौ अन्येषु उदाहरणेषु उपेन्द्रः रमेशः गङ्गोदकम् इत्यत्र किं कृतम् अकारस्य स्थानसाम्यं दृष्ट्वा इकारस्य स्थानसाम्यं दृष्ट्वा उभयोरपि नाम तुल्यस्थानकं भवति तुल्यस्थानकः भवति एकारः अकार उकारयोः स्थानसाम्यानुसारेण तुल्यस्थानकः भवति ओकारः इति एकारस्य ओकारस्य च तत्र गुणत्वेन अस्माभिः प्रसङ्गः अनिदः प्रसङ्गः नाम तत्र आदेशः आदेशत्वेन स गृहीतः उभयोरपि स्थानं रमेशः गङ्गोदकम् एतत् सर्वं सम्पन्नं प्रकृते कृष्णरिद्धिः इति वर्तते। अत्र अकारः परत्वेन यः ऋवर्णः वर्तते अज् स तु ऋटुरषाणां मूर्धा इति मूर्धस्थानिकः भवति किल तर्हि स्थानसाम्यात् द्रष्टव्यं चेत् इदानीं मूर्धस्थानिकः वर्णः यः कश्चन नास्ति तत्र गुणसंज्ञा यस्य वर्तते तर्हि पूर्वपरयोः उभयोरपि स्थाने एकः गुणः आदेशः स्यात् इत्युक्ते कः भवेत् इति प्रश्ने यदा कस्यापि स्थानसाम्यं नास्ति अकारेण अकारस्य भवितुम् अर्हति सः अन्यविषये परन्तु एकार ओकारविषये किं कर्तव्यं यतोहि अकारस्यापि स्थानसाम्यम् अकारेण वर्तते अकारेण नास्ति किल तस्मात् तत्र त्रयाणामपि प्रसङ्गः त्रयाणामपि प्रसङ्गः भवति तर्हि त्रिषु प्रसक्तेषु अकार एकार ओकारेषु प्रसक्तेषु त्रिषु कः गुणत्वेन ग्राह्यः इत्युक्ते तत्र एकारः ओकारस्तु रपरो न भविष्यतः इति अग्रे वक्ष्यते। अतः अकारेण नाम अकारांशे अकारेण साम्यं स्वीकृत्य ऋकारे तावत् रेफांशस्य साम्यं स्वीकृत्य अर् इति गुणत्वेन कश्चन वर्णः भविष्यति इतः परं नाम यः अण् भवति सः रपरस्सन् भविष्यति एव अतः केवलम् अकारमात्रं न इत्यादिषु अन्यत्र तावत् यत्र यत्र ऋकारस्य ऋवर्णस्य अण् कश्चन प्रसज्यते इत्युक्ते सः रपरस्सन्नेव प्रवर्तते इति नियमः कल्प्यते तस्मात् तत्सूत्रमिदानीम् उपस्थापयति ग्रन्थकारः किमित्युक्ते उरण् रपरः उरण् रपरः उः अण् रपरः इति वर्तते। उः इत्युक्ते ऋकारस्य ऋवर्णस्य इत्यर्थः नाम यदा तत्र पूर्वम् अस्माभिः ऋलुवर्णयोः मिदस्सावर्ण्यं वाच्यम् इत्यत्र आच आच ऋलौ ऋतुरषाणां मूर्धा इत्यत्र आच ऋवर्ण इति आच टुश्च इत्यादिरीत्या अस्माभिः तत्र विग्रहप्रदर्शनं कृतं तत्र किमुक्तमासीत् धातृमातृ इत्यादिशब्दवत् ऋवर्णस्य रूपाणि भवन्ति तस्मात् उः इत्युक्ते यथा धातृशब्दस्य धातुः इति भवति तद्वत् अत्रापि ऋवर्णस्य ऋ इत्यस्य उः इति षष्ठ्येकवचनम् एवं तर्हि उः
अण् रापरः षष्ठी वर्तते इति हेतोः स्थाने इति अनुवर्तते तेन उह स्थाने यः अण् भवति उह स्थाने यः अण् सः रपरः भवति रः परः यस्माद् इति रपरः एवम् अत्र तु रः परः यस्माद् इति तर्हि इदानीं गुणसंज्ञा येषां वर्णानां वर्तते त्रयाणां त्रिषु यदा अकारः अस्माभिः अकारांशसाम्येन दृश्यते रेफः यः वर्तते अकारांशे रेफस्य साम्ये मध्ये तत्र कृपया अन्यूट् मा कुर्वन्तु बहुवारं भवतां सविधे निवेदितमस्ति ऑडियो वीडियो सम्यक्तया म्यूट् कृत्वा भवन्तः प्रथमतः उपविशन्तु अन्येषां क्लेशः भवति रिकॉर्डिंग अत्र क्रियमाणमस्ति तत्रापि क्लेशः भवति इदानीं तत्र सी एस संपत्ति महोदय दृश्यन्ते तेषां वीडियो तावत् म्यूट् नास्ति कृपया एवं मा क्रियन्ता एतादृशाः प्रसङ्गाः मा आनीयन्त भवन्तः नैव बालाः सर्वेपि ज्येष्ठाः सन्ति मदपेक्षया ज्येष्ठाः एव बहवः प्रायः पश्यामश्चेत् अत्र कक्षायाम् अतः मया पुनः पुनः निवेदयितुं शक्यते आदेष्टुं नैव शक्यते इति पुनरपि प्रार्थना अतः प्रकृते रपरः इत्युक्ते रः परः यस्मात् र इत्युक्ते रवर्णः र नाम रेफः इति नाम रेफः परः यस्मात् तादृश एव अण् प्रसज्यते एवं एवञ्च इदानीं प्रकृते त्रिषु प्रसज्यमानेषु प्रसक्तेषु अकारांशमादाय अकारः ऋवर्णस्य रेफांशमादाय अर् इति गुणः तत्र भवति इत्युच्यते ऋलवर्णयोः सावर्ण्यमस्ति इति हेतोः यदा तत्र नाम र इत्युक्ते अत्र अस्ति किल सावर्ण्यं तु उक्तमेव तथापि तत्र रप्रत्याहारः अस्माभिः कश्चन उक्तः आसीत् आरम्भे यद् स्मरन्ति संज्ञाप्रकरणे एव लण्सूत्रस्थावर्णेन सह उच्चार्यमाणः वर्णः रलयोस्संज्ञा इत्युक्ते रेफ लकारश्च तत्र गृह्यते उभयोरपि ग्रहणं भवति किल अतः यत्र लुकारः नाम इदानीं तु प्रश्नरिद्धि इत्यत्र अकारः परत्वेन अज् भवति अवर्णात् ऋकारः क्वचित् तव् लकारः मम लकारः इत्यादि स्थलेषु यत्र अकारः वर्तते नाम अवर्णः ततः परत्वेन अज्वर्णः इत्युक्ते लुकारः भवति चेत् लवर्णः भवति चेत् तस्मिन् समये लपरः सन् प्रवर्तते इत्यपि तत्र ज्ञातव्यम् अत्र रपरः इत्यस्य खलु अत्र र इत्यनेन उभयोरपि ग्रहणं कर्तव्यम् रेफः परः यस्मात् लकारः परः यस्मात् इति तादृशरीत्या अनुप्रसज्यते इति वक्तव्यं तेन यत्र गुणः भवति ऋकारस्य अन्यत्रापि तर्हि तत्र ऋ इत्यस्य लपरः अल् इति एवं रपरः भवति चेत् अर् लपरः भवति चेत् अल् इति भविष्यति एवञ्च इदानीं ऋकारस्य गुणः कर्तव्यश्चेत् अर् इति गुणः भवति वृद्धिर्भवति चेत् आर् इति भविष्यति अनया रीत्या तत्र सर्वत्र व्यवस्था ज्ञातव्या तर्हि प्रकृते ऊः स्थाने यः अण् आगच्छति प्रसज्यते इत्यर्थः सः रपरः सन् प्रवर्तते तदेव तत्र लिखितं ऋ इतत्रिंशतः संज्ञा ऋ इति त्रिंशतः संज्ञा इत्युक्तम् एवं किल नाम ऋवर्णः लुवर्णश्च लुवर्णस्य द्वादशभेदाः तस्य दीर्घाभावात् इति तत्र प्रतिपादितमासीत् तत्स्थाने
तस्थाने यह अंसर अपरस्सन्नेव प्रवर्तते इति। एवं तत्र भाष्ये उक्तं तत्र इदानीं मध्ये प्रश्नः कश्चन कृतः वर्तते ऋकारस्य ऐत्येव गुणः कुतः भवति। तत्र ऋकारस्य इत्युक्ते इदानीं तत्र ऋकारस्य गुणवृद्धि अरारावेति तत्र भाष्ये उक्तमस्ति। भाष्ये ऋकारस्य गुणवृद्धिः अर इत्येव तत्र कश्चन प्रसंगः यदा आगतः एकस्य अंतरतम स्थानी नास्ति अपरस्य अंतरतम आदेशः कर्तव्यम् तर्हि तत्र भाष्ये समाहितं नष्टाश्व दग्धरथन्यायेन एकस्य इदानीं युद्धस्य प्रसंगः भवति चेत् युद्धे तावत् एकः अश्वः तादृशः तस्य रथः नष्टः समरथः दग्धः अपरः रथः सम्यक् वर्तते परन्तु तत्र अश्वः नष्टः तर्हि नष्टाश्व दग्धरथन्यायेन एकस्य अन्तरतमः आदेशः नास्ति अपरस्य अन्तरतमः स्थानी नास्ति इति कृत्वा उभयोरपि मिलित्वा यथा तत्र गुणः वा वृद्धिर्वा कर्तव्या चेत् इदानीम् अवर्णः तत्र वर्तते गुणसंज्ञकः अकारः अकारात् इदानीं कर्तव्यं चेत् एतादृशरीत्या कर्तव्यम् अतः एकस्य अन्तरतम आदेशः नास्ति अपरस्य अन्तरतम स्थानी नास्ति तर्हि किं कर्तव्यम् अतः ऋकारांशे विद्यमानः यः रेफांशः सः स्वीक्रियते अकारः अत्र वर्तते एव तद्रीत्या आर् इति गुणः भवति आर् इति वृद्धिर्भवति इति तत्र भाष्ये समाहितं पुरन्द्रपरः इति सूत्रे भाष्ये तत्सर्वं वर्तते तेन ज्ञायते अत्र अर् इत्येव गुणः भवति तथा अन्यच्च कारणं किम् इत्युक्ते एकारः ओकारश्च गुणसंज्ञकौ यौ वर्तेते तयोः ऋकारेण लुकारेण च स्थानसाम्यं नास्ति एव केवलम् अकारमात्रेण अस्ति ऋकारेण नास्ति कुत्रापि अतः तस्मात् अर् इति यदा गुणः उच्यते तदानीं ऋपुरुषाणां मूर्धा इति अर् इति रेफस्य ऋकारे यः रेफांशः तस्य ग्रहणेन ऋटुरषाणां मूर्धा इति मूर्धस्थानिकः रेफः गृह्यते अपोह विसर्जनीयानां कण्ठ इत्यतः अकारस्य तत्र कण्ठस्थानसाम्यमेतद्वयमपि आदाय अर् इति गुणः अल् इति गुणः तादृशरीत्या उच्यते आर् आल् इति वृद्धि तथा अस्ति तर्हि प्रकृते इदानीं तत्र अन्तर्तम्यात् कृष्णर्थिः इत्यत्र अर् तवल्कारः इत्यत्र अल् इति भवति इति एवम् उक्तम्। इदानीं प्रक्रियां द्रक्ष्यामः तत्र मध्ये रङ्गप्रियन्ति कथयन्ति तेषां किमपि न श्रूयते इति संश्लेषः भवति आत्मनः इत्यत्र संशयः अवर्णात् अचिपरे वा इति परे वा अत्र अचिपरे चेत् कथं रूपं कृपया सूचयन्तु तत्र ओडियो मध्ये क्लेशः भवति रङ्गप्रियन्ति भवन्तः एकवारं स्वीयम् एप् एकवारं परिशीलयन्तु किञ्चित् पूर्वं भवतां तत्र ईषदपि समस्या नासीत् इदानीं तत्र दिनद्वयात् भवतां तत्र सिस्टम् मध्ये समस्या वर्तते कृपया तत् परिशीलयन्तु तत्र एकवारम् अप्डेट् वा किमपि अपेक्षते चेत् तत् कुर्वन्तु ततः क्लेशः अपनीयते। तर्हि इदानीं तत्र उदाहरणं द्रष्टव्यं तत्र उदाहरणद्वयमस्ति एकम् उदाहरणं प्रश्नार्थी अपरं तावत् तवल्कारः इति तद्वयमपि द्रष्टव्यम् तत्र कृष्णर्थी इत्यत्र कृष्णस्य ऋद्धिः कृष्णर्थिः इति वक्तव्यं तत्र कृष्णरिद्धिः इत्यवस्थायां कृष्ण इत्यत्र अकारः परत्वेन अद्विवर्णः ऋकारः ऋवर्णः इति उभयोः स्थाने एकः अल् अर् इति इदानीं तत्र कृष्णर् इति भविष्यति नाम अकार ऋकार उभयोः पूर्वपरयोः स्थाने एकः आदेशः अर् इति भवति गुणादेशः तर्हि
कृष्णर धि इति वर्तते द्विध विधि इत्यत्र द्विध इ इत्यस्य किल तर्हि कृष्णर्थि इति वर्तते अस्याम् अवस्थायाम् इदानीं तवल्कारः इति अनन्तरं पश्यामः मध्ये तावत् मारयति सूत्रम् अचोरहाभ्यां द्वे कृष्ण कृष्ण अर् द्विध इ इति वर्तते तर्हि अचोरहाभ्यां द्वे किम् उक्तमासीत् तत्र अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वे वास्तः इति तर्हि अचः परत्वेन कृष्ण अर् इति वर्तते किल कृष्ण अर् इति तत्र अच् कृष्णर् इत्यत्र अकारः ततः परत्वेन रेफः वर्तते यदा गुणः कृतः कृष्णर् इति अचः परत्वेन विद्यमानः रेफः ततः परत्वेन इदानीं विद्यमानः यर्वर्णः तकारः नाम तकारः यः पूर्वकारः आसीत् वृद्धि तस्य द्वित्वं भवति विकल्पेन तर्हि कृष्णर् दि दि धि इ इदानीं धकारत्रयं धकारत्रयम् इत्युक्ते भूतपूर्वगत्या वक्तव्यं तत्र धकारः दृश्यते यद्यपि दि दि धि इ अनन्तरम् अस्यामवस्थायां पक्षे द्वित्वं भवति अस्यामवस्थायाम् इदानीं सूत्रम् आरभते लोपविधायकं सूत्रं झरो झरि सवर्णे झरो झरि सवर्णे झरः इति षष्ठ्यन्तं झरि इति सप्तम्यन्तं सवर्णे इति तस्य विशेषणं सवर्णे झरि झरः किं स्यात् लोपः हलो यमां यमी लोपः इत्यतः हलः इत्यनुवर्तते लोपः इत्यच इति च एवं तर्हि इदानीम् अनन्तरं झयोः अन्यत्र स्याम् इत्यतः अन्यत्र स्याम् इत्यपि अनुवर्तते तर्हि पश्यन्तु झरो झरि सवर्णे इति त्रिपदात्मकं यत् सूत्रमस्ति झरः इति षष्ट्यन्तं झरि इति सप्तम्यन्तं तस्य विशेषणतया पुनः सवर्णे इति सप्तम्यन्तं वर्तते तत्र हलः इति पञ्चम्यन्तं हलो यमां यमी लोपः इत्यतः अनुवर्तते तर्हि चतुर्थं पदं जातं लोपः इत्यपि ततः अनुवर्तते पञ्चमं पदं झयोः अन्यत्र स्याम् इत्यतः अन्यत्र स्याम् इति अनुवर्तते तद् इतोपि एकं पदम् आहत्य सूत्रार्थः एवं सम्पद्यते हलः इति पञ्चमी किल तर्हि हलः परस्य क्रमेण अर्थः स्वीकर्तव्यः परिभाषाप्रकरणे सर्वं भवद्भिः अधीतम् इदानीम् अर्थवर्णनं भवद्भिः स्वयं कर्तुं शक्यते हलः इति पञ्चमी तर्हि हलः परस्य झरः षष्ट्यन्तं किल तर्हि झरः लोपः इति प्रथमान्तं तर्हि झरः लोपः भवति कदा निमित्तं किं झरि सवर्णे झरि परे सवर्णे इति तद्विशेषणम् अतः सवर्णे झरि परे झरः झर्वर्णस्य लोपः भवति यदा सः झर्वर्णः हलः परत्वेन वर्तते एवं वा अर्थः उच्यताम् एवं वा अर्थः उच्यतां कथञ्चित् एवञ्च हलः परस्य झरः लोपः स्याद्वा अन्य झयोः अन्यत्र स्याम् इत्यतः अन्यत्र स्याम् इति अनुवर्तते तेन विकल्पः अत्र सम्भवति एवञ्च हलः परस्य झरः झर्वर्णस्य लोपः भवति सवर्णे झरि इत्यस्ति अनया रीत्या अत्र अतः तत्र प्रश्नानां समाधानम् अनन्तरं करिष्यामि एवञ्च तत्र किमस्ति इदानीं लोपः कर्तव्यः इदानीं तर्हि कृष्णर् दि दि धि इ तर्हि हल् इत्युक्ते रेफः ततः परत्वेन विद्यमानः झर्वर्णः
दकारः तस्य लोपः भवति सवर्णे झरि इति कृत्वा एकः दकारः नाम द्वित्वेन यः दकारः कृतः दकारः नाम भूतपूर्वगत्या दकारः इत्युच्यते एवञ्च तस्य पुनः लोपः भवति तर्हि द्वित्वं कृत्वा लोपेन पुनः सः अपनीतः तर्हि द्विधकारघटितं रूपं वर्तते तदेव इदानीं लिखति तत्र रूपत्रयं भवति नाम अचोरः प्रश्नर् द्विध इ इत्यवस्थायामपि झरो झरि सवर्ण इति प्रवर्तते हल् इत्युक्ते रेफः ततः परत्वेन विद्यमानः झर्वर्णः धकारः परत्वेन सवर्णे झरि धकारे परे लुप्यते इति तर्हि तत्र एक एव धकारः दृश्यते अतः कृष्णर्धिः इति एकं रूपं कृष्णर्धिः इति द्वितीयं रूपं कृष्णर्धिः इति तृतीयं रूपं दृश्यते नाम यदा कृष्णर्धि इत्यवस्थायां द्वित्वं क्रियते लोपस्तु न क्रियते तदानीं त्रिधं द्वित्वं कृत्वा पुनः लोपः क्रियते तदानीं द्विधमेव तदानीम् एवम् अनन्तरं द्वित्वं न क्रियते लोपः क्रियते तदानीम् एकधं रूपं तदेव लिखति द्वित्वाभावे लोपे सति द्वित्वाभावे द्वित्वं नास्ति लोपे सति एकधं प्रश्नर्थिः असति लोपे इत्युक्ते द्वित्वाभावे लोपः न क्रियते ऋद्धिः इति तत्र धकारद्वयं पूर्वमेव आसीत् असति लोपे अथवा द्वित्वलोपयोर्वा द्वित्वं विकल्पेन अथवा लोपो वा विकल्पेन तदानीं द्विधम् अनन्तरं सति द्वित्वे तत्र द्वितीये तावत् असति लोपे नाम द्वित्वाभावे असति लोपे द्वित्वाभावे लोपः नास्ति चेदपि तदानीं द्विधं सम्भवति द्वित्वलोपयोर्वा द्विधं द्वित्वलोपयोर्वा नाम द्वित्वं विकल्पेन मध्ये पुनः तत्र तदानीं त्रयं भवति एकस्य झरो झरि सवर्णे लोपः अथवा लोपयोर्वा एवं लोपस्य विकल्प तदानीं द्वित्वलोपयोर्वा द्विधम् इति एवम् अतः कृष्णर्दुधि इति आसीत् तत्र लोप नाम द्वित्वं न क्रियते लोपः द्वित्वं कृतं लोपश्च लोपोऽपि कृतः विकल्प्य तदानीं तत्र द्विधं सति द्वित्वे लोपे च असति द्वित्वं कृतं लोपश्च न कृतः तदानीं त्रिधम् इति तत्र रूपं लिखति कृष्णर्धिः इति रूपत्रयं तत्र उक्तं तदिदानीं प्रदर्शयामि पश्यन्तु एवं स्थितिर्वर्तते कृष्णवृद्धिः इति अस्ति गुणः इति सूत्रेण गुणः कर्तव्य उरण्ड्रपरः इति सूत्रसाहाय्येन अर् इति गुणः भवति पश्यन्तु कृष्ण अर् इति गुणः नाम अकार ऋकारयोः पूर्वपरयोः उभयोरपि स्थाने एकः अर् इति गुणः तर्हि द्युध् इ धि इत्यत्र एवमस्ति द्युध् इ एवं तस्याम् अवस्थायाम् अचोरहाभ्यां द्वे इति अचः परत्वेन विद्यमान अच् इत्युक्ते अकारः ततः परत्वेन विद्यमानः रेफः ततः यर्वर्णः अयं तस्य द्वित्वं नाम अत्रैव अस्य सोरि अस्य द्वित्वं कृतं तर्हि इतोपि एकः वर्णः अत्र आयाति कृते कृष्णर्दुग्ध इति दकार नाम एवं जातम् अस्याम् अवस्थायां झरोझरिसवर्णे इत्यनेन हलः परस्य झरः सवर्णे झरि लोपः स्यादि कस्यापि एकस्य क्रियते चेत् लोपः तर्हि द्विधम् इति रूपं भवति कृष्णर्धि एवं किञ्च अस्यामपि अवस्थायां झरोझरिसवर्णे इति प्रवर्तते
अचुराभ्याम इति विकल्पेन भवति यदत् बुद्धो स्थापयन् तत् कथं कथयामि। पुनः झरोझरी सवर्णे प्रवर्तते चेत् इतोपि एकः दकारः गच्छति तर्हि कृष्णर्धि इति एकं रूपम्। एतद् रूपं कदा वर्तते कृष्णर्धि इत्यत्र इदं यद् रूपम् अस्ति तद्भवति द्वित्वाभावे लोपे सति। नाम अत्र इयं या अवस्था आसीत् अत्र द्वित्वम् इदानीं द्वित्वं न कृतं पश्यन्तु अस्यामेव अवस्थायां द्विध इति अस्ति किल अस्यामेव अवस्थायाम् अस्माभिः झरोझरी सवर्णे इति क्रियते द्वित्वं न क्रियते लोपः क्रियते तर्हि कृष्णर्धि इति एकं रूपम्। अनन्तरम् अचोरहाभ्यां द्वे इति द्वित्वं कृतम् एवं द्वित्वं कृतं तर्हि त्रिधकारघटितं रूपं दृश्यते तस्मिन्नेव समये झरोझरी सवर्णे इति प्रवर्तते इति हेतोः तद् लिखति असति लोपे अत्र लोपः यदि न क्रियते नाम इयम् अवस्था तु तथैव अस्ति किल अतः लोपः नास्ति तर्हि असति लोपे नाम अत्र अस्माभिः लोपः कृतः झरोझरी सवर्णे अस्याम् अवस्थायां तर्हि असति लोपे लोपः न क्रियते झरोझरी सवर्णे तर्हि इयम् अवस्था प्राप्नोति अत्र दकारधकार द्विधकारघटितं रूपम्। इयमेव अवस्था यदा द्वित्वं क्रियते द्वित्वं कृत्वा विकल्पेन नाम द्वित्वमपि कृतम् अनन्तरं झरोझरी सवर्णे इत्यपि कृतं तदानीमपि इयमेव अवस्था भवति अतः द्वित्वलोपयोर्विकल्पेन प्रवृत्तौ इयमवस्था इति अतः एवं गन्तव्यं तद् यदुक्तं तत्र कौमुद्यां द्वित्वाभावे लोपे सति एकधम् असति लोपे द्विधम् अनन्तरं द्विधमेव कस्याम् अवस्थायां द्वित्वलोपयोर्विकल्पेन इयमेव अवस्था यदा उभयोरपि विकल्पेन प्रवृत्ति नाम द्वित्वमपि कृतं लोपस्तु न कृतः सति द्वित्वे लोपे च असति सति द्वित्वे अत्र द्वित्वं कृतं लोपश्च अयं न कृतः एतद् न भवति तदानीं त्रिधम् इति रीत्या एवं रूपाणि भवन्ति इत्युक्तम्। एतत्तु आसीत् यदा अर् इति गुणः भवति एतद् पङ्कज सिंह मध्ये कश्चित् वीडियो तावत् अन्म्यूट् कृतम् अस्ति कृपया तत् कुर्वन्तु। इदानीं तव अस्माभिः इदानीं द्रष्टव्यम् अत्र पश्यन्तु अकारः वर्तते अवर्णात् अचि परे इत्युक्ते द्विवर्णः अत्र तावत् अल् इति गुणः भवति चेत् अकारः इति अस्ति अवस्था अकारः इत्यत्रापि एवं क्रियतां किञ्चित् सौकर्यं भवति अकारः इति अस्ति अस्याम् अवस्थायां तत्र यणोमयो द्वे वाक्ये इत्यस्ति पूर्वम् एकं वार्तिकम् आगतं द्विपासे इत्यत्र यणोमयो द्वे वाक्ये इत्यत्र अस्माभिः व्याख्यानं कृतमासीत् विनिगमनविरहात् यणः इति पञ्चमी अथवा मयः इति पञ्चमी किं स्वीकर्तव्यम् इति लक्ष्यानुसारी व्याख्यानं कर्तव्यम् इति कृत्वा प्रकृते यणः इति पञ्चमी स्वीक्रियते मयः इति षष्ठी स्वीक्रियते तर्हि तस्मिन् पक्षे ककारस्य द्वित्वं भवति एवम् अतः यणोमयो द्वे वाच्ये इत्यत्र मयः इति यदा षष्ठी इति स्वीक्रियते यणः इत्यत्र पञ्चमी स्वीक्रियते चेत् तदानीम् अत्र ककारस्य द्वित्वं भवति तर्हि तव
आर इति वर्तते। अत पश्यन्तु अनचिच इत्यस्य अपि प्रवृत्तिः अचः परस्य यर्वर्णस्य इत्युक्ते लकारस्य द्वितीयं लोके तर्हि अत्र अनचिच इत्यपि प्रवर्तते। पुनः पुण्येन उच्यते मध्ये किमपि ऑडियो वीडियो अनम्यूट मा कुर्वन्तु पुनः पुनः निवेद्यते। एवञ्च अनचिच इत्यनेन ककारस्य द्वित्वम् अस्य द्वित्वं भवति। तावत् अनचिचेन लकारस्य द्वित्वं भवति। उभयमपि यणोमयद्वैवाच्य इत्यत्रापि वैकल्पिकत्वम् उक्तमस्ति अस्माभिः अत्रापि वैकल्पिकत्वम् अस्ति उक्तं। तर्हि उभयोरपि वैकल्पिकत्वम् अस्ति इत्युक्ते एकवारं द्वित्वं भवति। तर्हि अत्र लकारस्य द्वित्वं भवति चेत् लकारस्यापि द्वित्वं ककारस्यापि द्वित्वं तर्हि ए अनया रीत्या रूपम् एतत् तावत् रूपचतुष्टयं तर्हि तत्र भवति इति तेन नाम तदेव लिखन्ति यण इति पञ्चमी मय इति षष्ठी इति पक्षे ककारस्य द्वित्वं लस्य तु अनचि च इति तेन तवल्कारः इत्यत्र रूपचतुष्टयम् इति। एवञ्च प्रकृते पश्यन्तु रूपचतुष्टयं कथम् इत्युक्ते तत्र कारिकया सङ्गृह्णाति द्वित्वं लस्यैव कस्यैव द्वित्वं लस्यैव नाम इदानीम् एकैकस्य अत्र लिखामि द्वित्वं लस्यैव अनया रीत्या या स्थितिर्वर्तते किल तत्र प्रथमं रूपं किं भविष्यति इति क्रमेण कथयामि। तर्हि अस्यां तव लकारः इत्यस्ति किल अत्र पश्यन्तु तव लकारः इति अस्याम् अवस्थायां केवलं लकारमात्रस्य द्वित्वं क्रियते द्वित्वं लस्यैव तर्हि तव इति एकं द्वित्वं लस्यैव इति एकं रूपं कस्यैव कस्यैव इत्यत्र तव नाम अनचित इत्यनेन इदं द्वित्वं जातं विकल्पेन तद् न भवति तर्हि ककारस्य मात्रं द्वित्वं क्रियते लकारः इति एकं रूपं द्वितीयं रूपं भवति द्वित्वं लस्यैव कस्यैव नोभयोः उभयोरपि न भवति चेत् तवल्कारः इति सामान्यतया नाम अत्र यद् जातं गणोमयद्वैवाच्ये तदपि विकल्पेन तर्हि लकारस्य द्वित्वं न भवति अत्र लकारस्य तु न जातम् आसीत् तर्हि तस्यां लवल्कारः इति तृतीयं रूपं द्वित्वं लस्यैव कस्यैव नोभयोः नोभयो नाम उभयोरपि द्वित्वं न भवति उभयोरपि उभयोरपि द्वित्वं भवति चेत् एवं रूपेण चतुर्थं रूपम् इदं भविष्यति। तदेव कारिकया लिखितं द्वित्वं लस्यैव लस्यैव भवति चेत् अकारः अत्र मेलयामः अकारं मेलयामः द्वित्वं लस्यैव अनन्तरं द्वित्वं नाम अत्र अल् इति गुणः कृतः खलु सः अकारः अत्र आगतः इदानीं द्वित्वं लस्यैव कस्यैव नोभयोः उभयोरपि द्वित्वं नास्ति उभयोरपि उभयोरपि द्वित्वम् अस्ति इति कृत्वा एवं रूपचतुष्टयम् अत्र भवति इति वर्तते। द्वित्वं लस्यैव कस्यैव नोभयोरुभयोरपि तवल्कारादिशुद्धेर्बोध्यं रूप इदानीं तत्र सर्वैः सम्यक् दृष्टम् इति मन्ये विषयः नास्ति तर्हि इदानीं स्क्रीन् आफ् करोमि। एवं
इदानीं भवतां प्रश्नानां समाधानादिकम् उच्यते। मध्ये केचन प्रश्नाः आगताः, के प्रश्नाः इत्युक्ते तत्र किं दृश्यते महोदय रंगप्रिय? ओके संतोष, इदानीं किमपि न दृश्यते इति केन लिखितम्? झरोझरी सवर्णे इति यथासंख्यं न प्रवर्तते वा इति। तत्र झरोझरी सवर्णे इत्यत्र यथासंख्यं सवर्ण ग्रहण सामर्थ्यादेव न प्रवर्तते, यतो हि सवर्णे झरि एव लोपः भविष्यति, अन्यथा किं स्यात्? तत्र यथासंख्येन यदि तत् सिध्यति तर्हि तत्र तथा अपेक्षा नासीत्, किञ्च सवर्णग्रहणं कृतम् इति हेतोः अन्यत्र अवात्ताम् इत्यादि नाम तत्र तर्प्ता इत्यादिषु लोपः न भवति इत्यपि तत्र वर्तते एवम्। अतः सवर्णग्रहणसामर्थ्यादेव यथासंख्यं न प्रवर्तते इति ज्ञातव्यम् इति आगतम्। अन्यः प्रश्नस्तु नास्ति किल? अन्यदेकमासीत्, कृपया पुनः प्रदर्शयन्तु, तत्र नेट्वर्क् मध्ये क्लेशः भवति। अस्तु, एकवारं सामान्यतया प्रदर्शयामि रङ्गप्रियञ्जी, पश्यन्तु। कृष्णरिद्धिः इत्यत्र एवं प्रदर्शितम् अस्माभिः, कृष्णरिद्धिः इति वर्तते, कृष्ण इत्यत्र अकारः वर्तते, नकारात् अत्र विवर्णः वर्तते, तर्हि अवर्णात् अचि परे आद्गुणः इत्यनेन उरण्प्रपरः इति सूत्रसाहाय्येन अर् इति गुणः भवति पूर्वपरयोः स्थाने अर्। तर्हि अस्याम् अवस्थायाम् अचोरहाभ्यां द्वे प्रवर्तते, तर्हि धकारस्य द्वित्वम् इत्युच्यते, वस्तुतः अयं धकारः भूतपूर्वगत्या तत्र धकारः एव भवति इति कृत्वा अस्य द्वित्वम् उच्यते। द्वित्वं कृत्वा त्रिधकारघटितं रूपम् इदानीं दृश्यते। तत्र इदानीं झरोझरी सवर्णे क्रियते, तर्हि धकारद्वयघटितं रूपं वर्तते, तत्रापि झरोझरी सवर्णे प्रवर्तते इति कृत्वा कृष्णर्धि इति एकधकारघटितं रूपं भवति। अनन्तरं तर्हि तदेव तत्र लिखितम् आदौ द्वित्वाभावे, नाम अत्र किञ्च इयं या अवस्था वर्तते कृष्णर्धि इति, इयम् अवस्था द्वित्वात् प्रागपि आसीत्, पश्यन्तु अत्र केवलं गुणे कृते। अतः द्वित्वाभावे लोपे च कृते, द्वित्वाभावे लोपे च सति, लोपे सति किं भवति? अत्र द्वित्वाभावः वर्तते, अत्र द्वित्वम् अनन्तरं क्रियते, द्वित्वाभावे लोपे सति एकधं, तर्हि अस्याम् अवस्थायां द्वित्वं न कृतं, लोपः कृतः, तर्हि एकधम् इति रूपम् आगतम्। अनन्तरम् असति लोपे, असति लोपे इत्यस्य कः अर्थः? असति लोपे इत्यस्य अर्थः भवति द्वित्वाभावे असति लोपे, तर्हि द्वित्वाभावे लोपः न कृतः झरोझरि सवर्णे, तर्हि धकारद्वयघटितं रूपं भवति। ततः प्राक् द्वित्वलोपयोर्वा द्वित्वं प्रवर्तते, लोपोपि प्रवर्तते विकल्पेन, तदानीमपि इयमेव अवस्था भवति। अनन्तरं सति द्वित्वे द्वित्वं क्रियते अत्र अवस्थायां, लोपस्तु न क्रियते झरोझरि सवर्णे, तदानीं त्रिधं रूपं भवति इति कृष्णर्धि इति विषयः आसीत्। द्वितीयम् उदाहरणमासीत् तव लुकारः इति, तत्र तव लुकारः इत्यत्र तव इत्यत्र अकारः, अनन्तरं लुवर्णः वर्तते, तत्र उभयोरपि स्थाने नाम अकारलुकारयोः स्थाने अल्लिति गुणः कृतः एकः आदेशः। अनन्तरं यणोमयो द्वे वाच्ये, अनन्तरम् अनचि च इति सूत्रद्वयेन, अनचि च इत्यनेन लकारस्य द्वित्वं, यणोमयो द्वे वाच्ये इत्यनेन ककारस्य द्वित्वं कृतं चेत् एवं रूपेण लकारद्वयघटितं ककारद्वयघटितं रूपम् आगच्छति। तत्र कारिकया तत्र कथयति, यतो हि उभयोरपि वैकल्पिकत्वम् अस्ति, गणोमयो द्वे वाच्ये अनचि च इति उभयोरपि, अतः विकल्पेन प्रवर्तते इति हेतोः त्वं लस्येव, केवलं लकारस्य द्वित्वं भवति चेत् तव प्रवल्लकारः इति भवति, यदा द्वित्वं लस्येव, अनन्तरं कस्यैव ककारस्य द्वित्वं भवति चेत् तवल्कारः इति रूपं भवति। अनन्तरं नोभयोः उभयोरपि द्वित्वं नास्ति तवल्कारः इति, उभयोरपि द्वित्वमस्ति चेत् तवल्लकारः इति रूपं भवति इति रूपचतुष्टयमत्र वर्तते।
यदापर्यन्तम् अस्माभिः समाहितम्। ओके, अनन्तरम् अन्यः कश्चन प्रश्नः आसीत्, रथाश्वयोः उपमानं यदुक्तं तत् काभ्यं सम्यति, तत्र तत्र एवं कृतमस्ति, एकस्य यदा रथः नष्टः, नाम रथः दग्धः, अश्वः वर्तते, एक अपरस्य अश्वः नष्टः रथः वर्तते, तर्हि उभयोरपि मेलनं क्रियते चेत् उपयोगाय भवति। अश्वः नाम अनश्वः रथः यदि वर्तते, अविद्यमानः अश्वः यस्य रथस्य, तादृशः रथः भवति चेत् प्रवर्तना नास्ति, तस्य उपयोगः नास्ति किल, कार्यं किं कर्तुं शक्यते। एवमेव अश्वः वर्तते युद्धे, रथस्तु नास्ति, तर्हि किं कुर्यात् सारथि इत्यादिकम्। अतः परस्परं नाम यदा उभयमपि मेल्यते चेत्, उभयोर्मेलनेन सम्मेलनेन पुनः एकः रथः अश्वसंयुक्तः रथः तत्र उपयोगाय भवति, तद्वत् एकस्य तावत् स्थानिन नाम इदानीम् अर् इति कर्तव्यः खलु, गुणः गुणः वा वृद्धिर्वा पश्यन्तु, अर् आर् इति वर्तते, तस्मात् तत्र भाष्ये ऋकारस्य गुणवृद्धिररारावेति इति उक्तं, तत्र अरारावेदिति, तर्हि अर् आर् आव नाम अर् आर् एतावेव तत्र गुणवृद्धिः भवतः इत्युक्तं। तत्र हि इदानीम् अर् इति गुणः कर्तव्यश्चेत् अकारः यः वर्तते सः स्थानि किल, अन्तरतम आदेशः कर्तव्यश्चेत् केवलं पुनः तत्र अकारमात्रं कर्तुं न शक्यते, वर्णद्वयस्य स्थाने यादृशं नाम यादृशः आदेशः उभयोरपि तुल्यतया भवेत् तद् द्रष्टव्यं किल। अतः ऋवर्णे रेफांशः वर्तते इति कृत्वा रेफांशं गृहीत्वा अर् इति गुणः तत्र विहितः, आर् इति वृद्धिः तत्र विहिता इति वर्तते। अनन्तरं ऋकारस्य यदि मूर्धस्थानिकः भवति तादृशः आदेशः तत्र कः स्यात्, एवं किल, मूर्धस्थानिक नाम कश्चन नाम अदेङ्गुणः इत्यत्र मूर्धस्थानिक आदेशः इत्युक्ते गुणत्वेन कः भवेत्, यः कोऽपि नास्ति, तर्हि एकस्य अन्तरतमः आदेशः नास्ति, अपरस्य अन्तरतम स्थानी नास्ति इति कृत्वा उभयोरपि मिलित्वा नष्टाश्वदग्धरथन्यायेन अर् अल् इत्यादिरीत्या तत्र गुणः, अनन्तरम् आर् अल् इति वृद्धिः, तत् वृद्धिः च स्वीक्रियते इति तत्र उक्तम्। एवमस्ति तत्र प्रसङ्गः, तत्र भाष्ये तथा वर्तते। अनन्तरं यणोमयो इति वात्तिकस्य संयोगान्तसिद्धसूत्रसङ्ख्या स्वीकरणीय पूर्वपुरविधि निर्णय, यणोमयो द्वे वाच्य इति वार्तिकं कुत्र पठितम्, तत्र संयोगान्तस्य तदेव तत्रैव द्रष्टव्यं, नाम कस्मिन् सूत्रे इदं वार्तिकं पठितं तदेव पूर्वापरिरूपेण तदेव ग्राह्यं, यस्मिन् सूत्रे भाष्ये तद् वार्तिकम् आनीतं तत्रैव इति अस्ति। एवं तत्र तु वस्तुतः संयोगान्तस्य लोप इत्यत्र तु यणप्रतिषेधो वाच्य इति वर्तते, इदं तु यणोमयो द्वे वाच्य इति यद्वा वर्तते तत्र तावत् यरोनासिके अनुनासिको वा इत्यतः तदनुवर्तते वा ग्रहणम्, अतः तत्र भाष्ये पठितमिति मन्ये। अतः तत्र अष्टाध्यायीक्रमेण यस्मिन् सूत्रे यद्वार्तिकं पठितं तत्र तद्दृष्ट्या द्रष्टव्यम् इति, नष्ट अश्व गन्धर्वन्यायेन, कृपया नष्ट अश्व गन्धर्वन्यायः इति नास्ति भोः सुमति, नष्ट नष्टाश्व दग्धरथ इति, दग्धः रथः इति यस्य दग्धः रथः यत्र नाम नाम दग्धरथन्याय इत्युक्ते यस्मिन् न्याये किमुच्यते अश्वः नष्टः रथश्च दग्धः, अतः नष्टः अश्वः दग्धश्च रथः इति तत्र स्वीकर्तव्यं, गन्धर्व इति नास्ति। सुमति अवगतं किल, नष्टाश्वदग्धरथन्यायः इति, गन्धर्वन्यायः इति नास्ति। अनया रीत्या तर्हि अद्यतनपाठः भवद्भिः अवगतः स्यात्, सम्यक् तत्र प्रश्नाः ये आसन् तेषामपि समाधानम् अस्माभिः कृतमस्ति।
पुनः इदानीं वृद्धिरेचि इत्यारब्धव्यं तत् श्वः कुर्मः एवं तथा